श्री उच्छिष्टगणपति सहस्रनाम स्तोत्रम्। श्रीभैरव उवाच शृणु देवि रहस्यं मे यत्पुरा सूचितं मया तव भक्त्या गणेशस्य वक्षे नाम सहस्रकम्। श्रीदेव्युवाच ॐ भगवन् गणनाथस्य उच्छिष्टस्य महात्मनः श्रोतुं नाम सहस्रं मे हृदयं प्रोत्सुकायते। श्रीभैरव उवाच प्राङ्मुखे त्रिपुरानाथे जाता विघ्नकुलः शिवे मोहने मुच्यते चेतस्तैः सर्वैर्बलदर्पितैः तदा प्रभुं गणाध्यक्षं स्तुत्वा नाम सहस्रकैः विघ्ना दूरात् पलायन्ते कालरुद्रादिव प्रजाः तस्यानुग्रहतो देवी जातोऽहं त्रिपुरान्तकः तमद्यापि गणेशानं स्तौमि नाम सहस्रकैः तदद्य तव भक्त्याहं साधकानां हिताय च महागणपतेर्वक्षे दिव्यं नाम सहस्रकम्। ॐ अस्य श्री उच्छिष्टगणेश सहस्रनाम स्तोत्रमन्त्रस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमहागणपतिर्देवता गम्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं मम धर्मार्थकाममोक्षार्थे जपे विनियोगः। ॐ ह्रीं श्रीं क्लीं गणाध्यक्षो ग्लौं गं गणपतिर्गुणी गुणाढ्यो निर्गुणो गोप्ता गजवक्त्रो विभावसुः विश्वेश्वरो विभादीप्तो दीपनो धीवरो धनी सदा शान्तो जगत्त्राता विश्वावरतो विभाकरः विश्रम्भी विजयो वैद्यो वारान्निधिरनुत्तमः अणिमा विभवः श्रेष्ठो ज्येष्ठो गाथा प्रियो गुरुः सृष्टिकर्ता जगद्धर्ता विश्वभर्ता जगन्निधिः पतिः पीतविभूषाङ्को रक्ताक्षो लोहिताम्बरः विरूपाक्षो विमानस्थो विनीतः सदस्यः सुखी सात्वतः सात्विकः सत्यः शुद्धः शङ्करनन्दनः नन्दीश्वरो जयानन्दी वन्द्यः स्तुत्यो विचक्षणः दैत्यमर्दी सदाशिवो मदिरारुणलोचनः सारात्मा विश्वसारश्च विश्वसारो विलेपनः परं ब्रह्म परं ज्योतिः साक्षी त्र्यक्षो विकत्थनः विश्वेश्वरो वीरहर्ता सौभाग्यो भाग्यवर्धनः भृङ्गिरीटी भृङ्गमाली भृङ्गकोजितनादितः विनर्तको विनीतोऽपि विनतानन्दनार्चितः वैनतेयो विनम्राङ्गो विश्वनायकनायकः विराटको विराटश्च विदग्धो विधुरात्मभूः पुष्पदन्तः पुष्पहारी पुष्पमाला विभूषणः पुष्पेषु मथनः पुष्टो विवर्तः कर्तरीकरः अन्त्योऽन्तकश्चित्तगणाश्चित्तचिन्तापहारकः अचिन्त्यो चिन्त्यरूपश्च चन्दनाकुलमुण्डकः लोहितो लिपितो लुप्तो लोहिताक्षो विलोभकः लब्धाशयो लोभरतो लोभदो लङ्घ्यगर्धकः सुन्दरः सुन्दरी पुत्रः समस्तासुरघातकः नूपुराढ्यो विभवेन्द्रो नरनारायणो रविः विचारो वान्तदो वाग्मी वितर्की विजयीश्वरः सुजो बुद्धः सदारूपः सुखदः सुखसेवितः विकर्तनो विपच्चारी विनटो नटनर्तकः नटो नाट्यप्रियो नादो नन्तो नन्तगुणात्मकः गङ्गाजलपानप्रियो गङ्गातीरविहारकृत् गङ्गाप्रियो गङ्गजश्च वाहनादिपुरःसरः गन्धमादनसंवासो गन्धमादनकीलिकृत् गन्धानुलिप्तपूर्वाङ्गः सर्वदेवस्मरः सदा गणगन्धर्वराजेशो गणगन्धर्वसेवितः गन्धर्वपूजितो नित्यं सर्वरोगविनाशकः
गन्धर्वगणसंसेव्यो गन्धर्ववरदायकः गन्धर्वो गन्धमातङ्गो गन्धर्वकुलदैवतः गन्धर्वगर्भसंवेगो गन्धर्ववरदायकः गन्धर्वप्रबलार्तिघ्नो गन्धर्वगणसंयुतः गन्धर्वादिगुणानन्दो नन्दोऽनन्तगुणात्मकः विश्वमूर्तिर्विश्वधाता विनतास्यो विनर्तकः करालः कामदः कान्तः कमनीयः कलानिधिः कारुण्यरूपः कुटिलः कुलाचारी कुलेश्वरः विकरालो रणश्रेष्ठः संहारो हारभूषणः उरुरभ्यमुखो रक्तो देवता दयितौ रसः महाकालो महादंष्टो महोरगभयानकः उन्मत्तरूपः कालाग्नि रग्निसूर्येन्दुलोचनः सितास्यः सितमाल्यश्च सितदन्तः सितांशुमान् असितात्मा भैरवेशो भाग्यवान् भगवान् भवः गर्भात्मजो भगावासो भगदो भगवर्धनः शुभङ्करः शुचिः शान्तः श्रेष्ठः श्रव्यः शचीपतिः वेदाद्यो वेदकर्ता च वेदवेद्यः सनातनः विद्याप्रदो वेदरसो वैदिको वेदपारगः वेदध्वनिरतो वीरो वेदविद्यागमोऽर्थवेत् तत्त्वज्ञः सर्वगः साधुः सदयः सदसन्मयः शिवशङ्करः शिवसुतः शिवानन्दविवर्धनः शैत्यः श्वेतः शतमुखो मुग्धो मोदकभूषणः देवो दिनकरो धीरो धृतिमान् द्युतिमान्धवः शुद्धात्मा शुद्धमतिमान् शुद्धदीप्तिः शुचिव्रतः शरण्यः शौनकः शूरः शरदम्भोजधारकः दारकः शिखिवाहीष्टः सितः शङ्करवल्लभः शङ्करो निर्भयो नित्यो लयकृल्लास्य तत्परः लूतो लीलारसोल्लासी विलासी विभ्रमो भ्रमः भ्रमणः शशिभृः सूर्यः शनिर्धरणिनन्दनः बुधो विबुधसेव्यश्च बुधराजो बलंधरः जीवो जीवप्रदो जेता स्तुत्यो नित्यो रतिप्रियः जनको जनमार्गज्ञो जनरक्षणतत्परः जनानन्दप्रदाता च जनकाह्लादकारकः विबुधो बुधमान्यश्च जैनमार्गनिवर्तकः गच्छो गणपतिर्गच्छ नायको गच्छ गर्वः गच्छ राजोऽथ गच्छेथो गच्छ राजनमस्कृतः गच्छ प्रियो गच्छ गुरुर्गच्छत्राकृत्य मातुरः गच्छ प्रभुर्गच्छ चरो गच्छ प्रियकृताद्यमः गच्छ गीतगुणो गर्तो मर्यादा प्रतिपालकः गीर्वाणागमसारस्य गर्भो गीर्वाणदेवता गौरीसुतो गुरुवरो गौराङ्गो गणपूजितः परं पदं परं धाम परमात्मा कविः कुजः राहुर्दैत्यशिरश्छेदी केतुः कनककुण्डलः ग्रहेन्द्रो ग्रहितो ग्राह्यो अग्रणीर्घुर्घुरनादितः पर्जन्यः पीवरः पत्री पीनवक्ष्याः पराक्रमी वनेचरो वनस्पतिर्वनवासी स्मरोपमः पुण्यः पूतः पवित्रश्च परात्मा पूर्णविग्रहः पूर्णेन्दुसुकलाकारो मन्त्रपूर्णमनोरथः युगात्मा युगकृद्यज्वा याज्ञिको यज्ञवत्सलः यशस्यो यजमानेष्टो वज्रभृद्वज्रपञ्जरः मणिभद्रो मणिमयो मान्यो मीनध्वजाश्रितः मीनध्वजो मनोहारी योगिनां योगवर्धनः द्रष्टा स्रष्टा तपस्वी च विग्रही तापसप्रियः तपोमयस्तपोमूर्तिस्तपनश्च तपोधनः सम्पत्तिसदनाकारः सम्पत्तिसुखदायकः सम्पत्तिसुखकर्ता च सम्पत्तिशुभगाननः सम्पत्तिशुभदो नित्य सम्पत्तिश्च यशोधनः रुचको मेचकस्तुष्टः
प्रभुस्तोमरघातकः दण्डी चण्डांशुरव्यक्तः कमण्डलुधरो नघः कामी कर्मरतः कालः कोलः क्रन्दितदिक्तटः भ्रामको जातिपूज्यश्च जाड्यः जडसूदनः जालन्धरो जगद्वासी हास्यकृद्गहनो गुहा हविष्मान् हव्यवाहाक्षो हाटको हाटकाङ्गदः सुमेरुर्हिमवान् होता हरपुत्रो हलङ्कषः हालाप्रियो हृदा शान्तः कान्ता हृदयपोषणः शोषणः क्लेशः क्रूरः कठोरः कठिनाकृतिः कुबेरो धीमयो ध्याता ध्येयो धीमान् दयानिधिः दविष्ठो दमनो हृष्टो दाता त्राता पिता समः निर्गतो नैगमो गम्यो निर्जयो जटिलो जरः जनजीवो जितारातिर्जगद्व्यापी जगन्मयः चामीकरनिभो नाभ्यो नलिनायतलोचनः रोचनो मोचको मन्त्री मन्त्रकोटिसमाश्रितः पञ्चभूतात्मकः पञ्च सायकः पञ्चवक्त्रकः पञ्चमः पश्चिमः पूर्वः पूर्णः कीर्णालकः कुणिः कठोरहृदयो ग्रीवा लङ्कृतो ललिताशयः लोलचित्तो बृहन्नासो मासपक्षर्तुरूपवान् ध्रुवो द्रुतगतिर्बन्धो धर्मी नाकिप्रियो नलः अङ्गुल्यग्रस्थभुवनो भुवनैकमलापः सागरः स्वर्गतिः स्वक्षः सानन्दः साधुपूजितः सतीपतिः समरसः सनकः सरलः सरः सुरप्रियो वसुमतिर्वासवो वसुपूजितः वित्तदो वित्तनाथश्च धनिनां धनदायकः राजीवनयनः स्मार्तः स्मृतिदः कृत्तिकाम्बरः अश्विनोऽश्वमुखः शुभ्रो भरणो भरणीप्रियः कृत्तिकासनकः कोलो रोहिणी रमणोपमः रोहिणीय प्रेमकरो रोहिणी मोहनो मृगः मृगराजो मृगशिरा माधवो मधुरध्वनिः आरद्राननो महाबुद्धिर्महोरगविभूषणः भ्रूषेपदत्तविभवो भ्रूकरालः पुनर्मयः पुनर्देवः पुनर्जेता पुनर्जीवः पुनर्वसुः तिमिरास्तिमिकेतुश्च तिमिषासुरघातनः तिष्यस्तुलाधरो जृम्भो विश्लेषाश्लेषदानराट् मानदो माधवो माधो वाचालो मघवोपमः मध्यो मघाप्रियो मेघो महाशुण्डो महाभुजः पूर्वफाल्गुनिकः स्पीता फल्गुरुत्तरफाल्गुनः फेनिलो ब्रह्मदो ब्रह्मा सप्ततन्तुसमाश्रयः घोणाहस्तश्चतुर्हस्तो हस्तिवन्ध्यो हलायुधः चित्राम्बरार्चितपदः स्वस्तिदः स्वस्तिनिग्रहः विशाखः शिखिसेव्यश्च शिखिध्वजसहोदरः अणुरेणोत्करः स्पारो रुरुरेणुसुतो नरः अनुराधाप्रियो राधः श्रीमाञ्छुल्कः शुचिस्मितः ज्येष्ठः श्रेष्ठार्चितपदो मूलं च त्रिजगद्गुरुः शुचिश्चैव पूर्वाषाढश्चोत्तराषाढ ईश्वरः श्रव्योऽभिजितनन्दात्मा श्रवो वेपि ददानवः श्रावणः श्रवणः श्रोता धनी धन्यो धनिष्ठकः शातातपः शातकुम्भः सुरज्योतिः शताभिषक् पूर्वाभाद्रपदो भद्रश्चोत्तरा भाद्रपादितः रेणुकातनयो रामो रेवती रमणो रमी आश्वयुक् कार्तिकेयेष्टो मार्गशीर्षो मृगोत्तमः पोषेश्वरः फाल्गुनात्मा वसन्तश्चैत्रको मधुः राज्यदोभिजितात्मेयस्तारेशस्तारकद्युतिः प्रतीतः प्रोर्जितः प्रीतः परमः परमोहितः परः पञ्चभूः पञ्च वायुपूज्य परिग्रह पुराणागमविद्योगी महिषो रासभूग्रजः ग्रहो मेषो मृषो मन्दो मन्मथो मिथुनाकृतिः कल्पभृत्कटको दीपो मर्कटः कर्कटो धृणिः
कुक्कुटो वनजो हंसः परमहंसः श्रृगालकः सिंहासनाभूष्यो मद्गुरुमूषकवाहनः पुत्रदो नरकत्राता कन्याप्रीतः कुलोद्वः अतुल्यरूपो बलदस्तुल्यभृत्तुल्यसाक्षिकः अलिश्चापधरो धन्वी कच्छपो मकरो मणिः कुम्भभृत्कलशः कुब्जो मीनमांससुतर्पितः राशिताराग्रहमयस्तिथिरूपो जगद्विभुः प्रतापी प्रतिपत्प्रेयो द्वितीयो द्वैतनिश्चितः त्रिरूपश्च तृतीयाग्निस्त्रयीरूपस्त्रयीतनुः चतुर्थी वल्लभो देवो परागः पञ्चमीश्वरः षड्रसास्वादविज्ञानः षष्ठी षष्टिकवत्सलः सप्तार्णवगतिः सारः सप्तमीश्वररोहितः अष्टमी नन्दनोत्तंसो नवमी भक्तिभावितः दशदिक्पतिपूज्यश्च दशमी द्रुहिणोद्धृतः एकादशात्मगणयो द्वादशी युगचर्चितः त्रयोदशमणिस्तुत्यश्चतुर्दशस्वरप्रियः चतुर्दशेन्द्रसंस्तुत्यः पूर्णिमानन्दविग्रहः दर्शो दर्शनश्च वानप्रस्थो महेश्वरः मौर्वी मधुरवाङ्मूल मूर्तिमान् मेघवाहनः महागजो जितक्रोधो जितशत्रुर्जयाश्रयः रौद्रो रुद्रप्रियो रुद्रो रुद्रपुत्रो घनाशनः भवप्रियो भवानीष्टो भारभृद्भूतभावनः गान्धर्वकुशलो कुण्ठो वैकुण्ठो विष्ठरस्रवाः वृत्रः विघ्नः शिरः समस्तदुःखतापः मञ्जुलो मार्जरो मत्तो दुर्गापुत्रो दुरालसः अनन्तचित्सुधाधूरो वीरो वीर्यैकसाधकः भास्वन्मुकुटमाणिक्यः कूजत्किङ्किणिजालकः शुण्डाधारी तुण्डचलः कुण्डलीमुण्डमालकः पद्माक्षः पद्महस्तश्च पद्मनाभसमर्चितः उद्धृताधारदन्ताढ्यो मालाभूषणभूषितः मारदो वारणो लोल श्रवणः शूर्पकर्णकः बृहदुल्लासनासाढ्यो व्याप्तत्रैलोक्यमण्डलः रत्नमण्डलमध्यस्थः कृशानुरूपशीलकः बृहत्कर्णाञ्चलोद्भूत वायुवीजितदिक्तटः बृहदास्य रवाक्रान्त भीतब्रह्माण्डभाण्डकः बृहत्पादसमाक्रान्त सप्तपातालदीपितः बृहद्दन्तकृताद्युग्र रणानन्दरसालसः बृहद्धस्तधृताशेष युधनिर्जितदानवः स्फुरत्सिन्दूरवदनः स्फुरत्तेजोऽग्निलोचनः उद्दीपितमणिः स्फूर्जन् नूपुरध्वनिनादितः चलत्तोयप्रवाहाढ्यो नदीजलकणाकरः भ्रमत्कुञ्जरसङ्घात वन्दिताङ्घ्रिसरोरुह ब्रह्माच्युतमहारुद्र पुरःसरसुरार्चितः अशेषशेषप्रभृति व्यालजालोपसेवितः गर्जत्पञ्चाननाराव व्याप्ताकाशधरातलः हा हा हू हू गतात्युग्र स्वरविभ्रान्तमानसः पञ्चाशद्वर्णबीजाख्य मन्त्रमन्त्रितविग्रह वेदान्तशास्त्रपीयूष धाराप्लावितभूतलः शङ्खध्वनिसमाक्रान्त पातालादिनभस्थलः चिन्तामणिर्महामल्लो बल्लहस्तो बलिः कविः कृतत्रेतायुगोल्लास भासमानजगत्त्रयः द्वापरः परलोकैकः कर्मध्वान्तसुधाकरः सुधासिक्तवपुर्व्यासो ब्रह्माण्डादिकबाहुकः अकारादिक्षकारान्त वर्णपङ्क्तिसमुज्ज्वलः अकाराकारप्रोद्गीत ताननादनिनादितः इकाररेकारमत्राढ्य मालाभ्रमणलालसः उकारोकारप्रोद्गारी घोरनागोपवीतकः रिवर्णाङ्कितरिकारी पद्मद्वयसमुज्ज्वलः लृकारयुतलृकार शङ्खपूर्णदिगन्तरः
एकारैककार गिरिजा स्तनपान विचक्षणः ओकार औकार विश्वादि कृत सृष्टि क्रमालसः अङ् अह वर्णावली व्याप्त पादादिशीर्षमण्डलः कर्णतालकृतात्युच्चैर् वायुवीजित निर्झरः खगेश ध्वजरत्नाङ्क किरीटारुणपादकः गर्विताशेष गन्धर्व गीत तत्परश्रोत्रकः घनवाहन वागीश पुरःसरसुरार्चितः अंवर्णामृतधाराढ्य शोभमानैकदन्तकः चन्द्रकुङ्कुमजम्बाल लिप्तसिन्दूरविग्रह छत्रचामररत्नाढ्य भृगुटालङ्कृताननः जटाबद्धमहानर्घ मणिपङ्क्तिविराजितः झङ्कारी मधुपभ्रात गाननादविनादितः यौवर्णकृतसंहार दैत्यासृक्पर्णमुद्गरः ठकाराख्याफलास्वाद वेपिताशेषमूर्धजः ठकाराद्य ढकाराङ्क ढकारानन्दतोषितः लवण्णामृतपीयूष धाराधार सुधाकरः ताम्रसिन्दूरपूजाढ्य ललाटफलकच्छविः थकार घनपङ्क्त्याति सन्तोषिता द्विजव्रजः दयामृतहृदम्भोज धृतत्रैलोक्यमण्डलः धनदादिमहायक्ष संसेवितपदाम्बुजः नमिताशेषदेवौघ किरीटमणिरञ्जितः परवर्गापवर्गादि भोगच्छेदनदक्षकः फणिचक्रसमाक्रान्त गलमण्डलमण्डितः बद्धभ्रूयुगभीमोग्र सन्तर्जितसुरसुरः भवानी हृदयानन्द वर्धनैकनिशाकरः मदिराकलशस्फीत करालैककराम्बुजः यज्ञान्तराय सङ्घात सञ्जीकृतवरायुधः रत्नाकरसुताकान्ति क्रान्तिकीर्तिविवर्धनः लम्बोदर महाभीमा वपुरदीप्तकृतासुरः वरुणादिदिगीशान स्वर्चितार्चनचर्चितः शङ्करैकप्रियप्रेम नयनान्दवर्धनः षोडशस्वरितालाप गीतगानविचक्षणः समस्तदुर्गतिसरिन् नाथोत्तारणकोड्डुपः हरादिब्रह्मवैकुण्ठ ब्रह्मगीतादिपाठकः क्षमापूरितहृत्पद्मा संरक्षितचराचरः ताराङ्कमन्त्रवर्णैका विग्रहोज्ज्वलविग्रह अकारादिक्षकारान्त विद्याभूषितविग्रह ॐ श्रीविनायको ॐ ह्रीं विघ्नाध्यक्षो गणाधिपः हेरम्बो मोदकाहारो वक्रतुण्डो विधिस्मृतः वेदान्तगीतो विद्यार्थी सिद्धमन्त्रः षडक्षरः गणेशो वरदो देवो द्वादशाक्षरमन्त्रितः सप्तकोटिमहामन्त्र मन्त्रिताशेषविग्रह गाङ्गेयो गणसेव्यश्च ॐ श्रीद्वैमातुरः शिवः ॐ ह्रीं श्रीं क्लीं ग्लौं गं देवो महागणपतिः प्रभुः इदं नाम सहस्रं तो महागणपतिः स्मृतं गुह्यं गोप्यतमं सिद्धं सर्वतन्त्रेषु गोपितं सर्वमन्त्रमयं दिव्यं सर्वविघ्नविनाशनं ग्रहतारामयं राशि वर्णपङ्क्तिसमन्वितं सर्वाविद्यामयं ब्रह्म साधनं साधकप्रियं गणेशस्य च सर्वस्वं रहस्यं त्रिदिवौकसां यथेष्टफलदं लोके मनोरथप्रपूरणम् अष्टसिद्धिमयं श्रेष्ठं साधकानां जयप्रदं विनार्चनं विना होमं विना न्यासं विना जपम् अणिमाद्यष्टसिद्धीनां साधनं स्मृतिमात्रतः चतुर्थ्यामर्धरात्रे तु पठेन्मन्त्रे चतुष्पथे लिखेद्भोर्जे महादेवी पुण्यं नाम सहस्रकम् धारयेत्तं चतुर्दश्यां मध्याह्ने मूर्ध्नि वा भुजे योषिद्वामकरे चैव पुरुषो दक्षिणे भुजे स्तम्भयेदपि ब्रह्माणं मोहयेदपि शङ्करं वशयेदपि त्रैलोक्यं मारयेदखिलान् नृपोन्
उच्चाटये च गीर्वाणं शमये च धनञ्जयं वन्ध्यापुत्रं लभेच्छीघ्रं निर्धनो धनमाप्नुयात् त्रिवारं यः पठेद्रात्रौ गणेशस्य पुरः शिवे नग्नः शक्तियुतो देवी भुक्त्वा भोगान्यथेप्सितान् प्रत्यक्षवरदं पश्येत् गणेशं साधकोत्तमः य इदं पठते नाम्नां सहस्रं भक्तिपूर्वकं तस्य वित्तादिविभवो धारायुः सम्पदः सदा रणे राजमये द्योते पठेन्नाम सहस्रकं सर्वत्र जयमाप्नोति गणेशस्य प्रसादतः इतीदं पुण्यसर्वस्वं मन्त्रनाम सहस्रकं महागणपतिः पुण्यं गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच शृणु देवि रहस्यं मे यत्पुरा सूचितं मया तव भक्त्या गणेशस्य वक्ष्ये नाम सहस्रकम्। श्रीदेव्युवाच ॐ भगवन् गणनाथस्य उच्छिष्टस्य महात्मनः श्रोतुं नाम सहस्रं मे हृदयं प्रोत्सुकायते। श्रीभैरव उवाच प्राङ्मुखे त्रिपुरानाथे जाता विघ्नकुलः शिवे मोहने मुच्यते चेतस्तैः सर्वैर्बलदर्पितैः तदा प्रभुं गणाध्यक्षं स्तुत्वा नाम सहस्रकैः विघ्ना दूरात् पलायन्ते कालरुद्रादिव प्रजाः तस्यानुग्रहतो देवी जातोऽहं त्रिपुरान्तकः तमद्यापि गणेशानं स्तौमि नाम सहस्रकैः तदद्य तव भक्त्याहं साधकानां हिताय च महागणपतेर्वक्षे दिव्यं नाम सहस्रकम्। ॐ अस्य श्री उच्छिष्ट गणेश सहस्रनाम स्तोत्र मंत्रस्य श्रीभैरव ऋषिः गायत्री छन्दः श्री महागणपतिर्देवता गम्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं मम धर्मार्थ काम मोक्षार्थे जपे विनियोगः। ॐ ह्रीं श्रीं क्लीं गणाध्यक्षो ग्लौं गं गणपतिर्गुणी गुणाढ्यो निर्गुणो गोप्ता गजवक्त्रो विभावसुः विश्वेश्वरो विभादीप्तो दीपनो धीवरो धनी सदा शान्तो जगत्त्राता विश्वावरतो विभाकरः विश्रम्भी विजयो वैद्यो वारान्निधिरनुत्तमः अणिमा विभवः श्रेष्ठो ज्येष्ठो गाथा प्रियो गुरुः सृष्टिकर्ता जगद्धर्ता विश्वभर्ता जगन्निधिः पतिः पीतविभूषाङ्को रक्ताक्षो लोहिताम्बरः विरूपाक्षो विमानस्थो विनीतः सदस्यः सुखी सात्वतः सात्विकः सत्यः शुद्धः शङ्करनन्दनः नन्दीश्वरो जयानन्दी वन्द्यः स्तुत्यो विचक्षणः दैत्यमर्दी सदाशिवो मदिरारुणलोचनः सारात्मा विश्वसारश्च विश्वसारो विलेपनः परं ब्रह्म परं ज्योतिः साक्षी त्र्यक्षो विकत्थनः विश्वेश्वरो वीरहर्ता सौभाग्यो भाग्यवर्धनः भृङ्गिरीटी भृङ्गमाली भृङ्गकोजितनादितः विनर्तको विनीतोऽपि विनतानन्दनार्चितः वैनतेयो विनम्राङ्गो विश्वनायकनायकः विराटको विराटश्च विदग्धो विधुरात्मभूः पुष्पदन्तः पुष्पहारी पुष्पमाला विभूषणः पुष्पेषु मथनः पुष्टो विवर्तः कर्तरीकरः अन्त्योऽन्तकश्चित्तगणाश्चित्तचिन्तापहारकः अचिन्त्योचिन्त्यरूपश्च चन्दनाकुलमुण्डकः लोहितो लिपितो लुप्तो लोहिताक्षो विलोभकः लब्धाशयो लोभरतो लोभदोलङ्घ्यगर्धकः सुन्दरः सुन्दरी पुत्रः समस्तासुरघातकः नूपुराढ्यो विभवेन्द्रो नरनारायणो रविः विचारो वान्तदो वाग्मी
वितर्के विजयीश्वरः सुजो बुद्धः सदारोपः सुखदः सुखसेवितः विकरतनो विपच्चारी विनटो नटनर्तकः नटो नाट्यप्रियो नादो नन्तो नन्तगुणात्मकः गङ्गाजलपानप्रियो गङ्गातीरविहारकृत् गङ्गाप्रियो गङ्गजश्च वाहनादिपुरःसरः गन्धमादनसंवासो गन्धमादनकीलिकृत् गन्धानुलिप्तपूर्वाङ्गः सर्वदेवस्मरः सदा गणगन्धर्वराजेशो गणगन्धर्वसेवितः गन्धर्वपूजितो नित्यं सर्वरोगविनाशकः गन्धर्वगणसंसेव्यो गन्धर्ववरदायकः गन्धर्वो गन्धमातङ्गो गन्धर्वकुलदैवतः गन्धर्वगर्भसंवेगो गन्धर्ववरदायकः गन्धर्वप्रबलार्तिघ्नो गन्धर्वगणसंयुतः गन्धर्वादिगुणानन्दो नन्दोऽनन्तगुणात्मकः विश्वमूर्तिर्विश्वधाता विनतास्यो विनर्तकः करालः कामदः कान्तः कमनीयः कलानिधिः कारुण्यरूपः कुटिलः कुलाचारी कुलेश्वरः विकरालो रणश्रेष्ठः संहारो हारभूषणः उरुरभ्यमुखो रक्तो देवता दयितौ रसः महाकालो महादंष्टो महोरगभयानकः उन्मत्तरूपः कालाग्नि रग्निसूर्येन्दुलोचनः सितास्यः सितमाल्यश्च सितदन्तः सितांशुमान् असितात्मा भैरवेशो भाग्यवान् भगवान् भवः गर्भात्मजो भगावासो भगदो भगवर्धनः शुभङ्करः शुचिः शान्तः श्रेष्ठः श्रव्यः शचीपतिः वेदाद्यो वेदकर्ता च वेदवेद्यः सनातनः विद्याप्रदो वेदरसो वैदिको वेदपारगः वेदध्वनिरतो वीरो वेदविद्यागमोऽर्थवेत् तत्त्वज्ञः सर्वगः साधुः सदयः सदसन्मयः शिवशङ्करः शिवसुतः शिवानन्दविवर्धनः शैत्यः श्वेतः शतमुखो मुग्धो मोदकभूषणः देवो दिनकरो धीरो धृतिमान् द्युतिमान्धवः शुद्धात्मा शुद्धमतिमान् शुद्धदीप्तिः शुचिव्रतः शरण्यः शौनकः शूरः शरदम्भोजधारकः दारकः शिखिवाहीष्टः सितः शङ्करवल्लभः शङ्करो निर्भयो नित्यो लयकृल्लास्य तत्परः लूतो लीलारसोल्लासी विलासी विभ्रमो भ्रमः भ्रमणः शशिभृः सूर्यः शनिर्धरणिनन्दनः बुधो विबुधसेव्यश्च बुधराजो बलंधरः जीवो जीवप्रदो जेता स्तुत्यो नित्यो रतिप्रियः जनको जनमार्गज्ञो जनरक्षणतत्परः जनानन्दप्रदाता च जनकाह्लादकारकः विबुधो बुधमान्यश्च जैनमार्गनिवर्तकः गच्छो गणपतिर्गच्छ नायको गच्छ गर्वः गच्छ राजोऽथ गच्छेथो गच्छ राजनमस्कृतः गच्छ प्रियो गच्छ गुरुर्गच्छत्राकृत्य मातुरः गच्छ प्रभुर्गच्छ चरो गच्छ प्रियकृताद्यमः गच्छ गीतगुणो गर्तो मर्यादा प्रतिपालकः गीर्वाणागमसारस्य गर्भो गीर्वाणदेवता गौरीसुतो गुरुवरो गौराङ्गो गणपूजितः परं पदं परं धाम परमात्मा कविः कुजः राहुर्दैत्यशिरश्छेदी केतुः कनककुण्डलः ग्रहेन्द्रो ग्रहितो ग्राह्यो अग्रणीर्घुर्घुरनादितः पर्जन्यः पीवरः पत्री पीनवक्ष्याः पराक्रमी वनेचरो वनस्पतिर्वनवासी स्मरोपमः पुण्यः पूतः पवित्रश्च परात्मा पूर्णविग्रहः पूर्णेन्दुसुकलाकारो
मन्त्रपूर्णमनोरथः युगात्मा युगकृद्यज्वा याज्ञिको यज्ञवत्सलः यशस्यो यजमानेष्टो वज्रभृद्वज्रपञ्जरः मणिभद्रो मणिमयो मान्यो मीनध्वजाश्रितः मीनध्वजो मनोहारी योगिनां योगवर्धनः द्रष्टा स्रष्टा तपस्वी च विग्रही तापसप्रियः तपोमयस्तपोमूर्तिस्तपनश्च तपोधनः सम्पत्तिसदनाकारः सम्पत्तिसुखदायकः सम्पत्तिसुखकर्ता च सम्पत्तिशुभगाननः सम्पत्तिशुभदो नित्य सम्पत्तिश्च यशोधनः रुचको मेचकस्तुष्टः प्रभुस्तोमरघातकः दण्डी चण्डांशुरव्यक्तः कमण्डलुधरो नघः कामी कर्मरतः कालः कोलः क्रन्दितदिक्तटः भ्रामको जातिपूज्यश्च जाड्यः जडसूदनः जालन्धरो जगद्वासी हास्यकृद्गहनो गुहा हविष्मान् हव्यवाहाक्षो हाटको हाटकाङ्गदः सुमेरुर्हिमवान् होता हरपुत्रो हलङ्कषः हालाप्रियो हृदा शान्तः कान्ता हृदयपोषणः शोषणः क्लेशः क्रूरः कठोरः कठिनाकृतिः कुबेरो धीमयो ध्याता ध्येयो धीमान् दयानिधिः दविष्ठो दमनो हृष्टो दाता त्राता पिता समः निर्गतो नैगमो गम्यो निर्जयो जटिलो जरः जनजीवो जितारातिर्जगद्व्यापी जगन्मयः चामीकरनिभो नाभ्यो नलिनायतलोचनः रोचनो मोचको मन्त्री मन्त्रकोटिसमाश्रितः पञ्चभूतात्मकः पञ्च सायकः पञ्चवक्त्रकः पञ्चमः पश्चिमः पूर्वः पूर्णः कीर्णालकः कुणिः कठोरहृदयो ग्रीवा लङ्कृतो ललिताशयः लोलचित्तो बृहन्नासो मासपक्षर्तुरूपवान् ध्रुवो द्रुतगतिर्बन्धो धर्मी नाकिप्रियो नलः अङ्गुल्यग्रस्थभुवनो भुवनैकमलापः सागरः स्वर्गतिः स्वक्षः सानन्दः साधुपूजितः सतीपतिः समरसः सनकः सरलः सरः सुरप्रियो वसुमतिर्वासवो वसुपूजितः वित्तदो वित्तनाथश्च धनिनां धनदायकः राजीवनयनः स्मार्तः स्मृतिदः कृत्तिकाम्बरः अश्विनोऽश्वमुखः शुभ्रो भरणो भरणीप्रियः कृत्तिकासनकः कोलो रोहिणी रमणोपमः रोहिणीयप्रेमकरो रोहिणी मोहनो मृगः मृगराजो मृगशिरा माधवो मधुरध्वनिः आरद्राननो महाबुद्धिर्महोरगविभूषणः भ्रूषेपदत्तविभवो भ्रूकरालः पुनर्मयः पुनर्देवः पुनर्जेता पुनर्जीवः पुनर्वसुः तिमिरास्तिमिकेतुश्च तिमिषासुरघातनः तिष्यस्तुलाधरो जृम्भो विश्लेषाश्लेषदानराट् मानदो माधवो माधो वाचालो मघवोपमः मध्यो मघाप्रियो मेघो महाशुण्डो महाभुजः पूर्वफाल्गुनिकः स्पीता फल्गुरुत्तरफाल्गुनः फेनिलो ब्रह्मदो ब्रह्मा सप्ततन्तुसमाश्रयः घोणाहस्तश्चतुर्हस्तो हस्तिवन्ध्यो हलायुधः चित्राम्बरार्चितपदः स्वस्तिदः स्वस्तिनिग्रहः विशाखः शिखिसेव्यश्च शिखिध्वजसहोदरः अणुरेणोत्करः स्पारो रुरुरेणुसुतो नरः अनुराधाप्रियो राधः श्रीमाञ्छुल्कः शुचिस्मितः ज्येष्ठः श्रेष्ठार्चितपदो मूलं च त्रिजगद्गुरुः शुचिश्चैव पूर्वाषाढश्चोत्तराषाढ ईश्वरः श्रव्योऽभिजितनन्दात्मा श्रवो वेपि ददानवः श्रावणः श्रवणः श्रोता धनी धन्यो धनिष्ठकः शातातपः शातकुम्भः सुरज्योतिः शताभिषक्
पूर्वा भाद्रपदो भद्रश्चोत्तरा भाद्रपादितः रेणुकातनयो रामो रेवती रमणो रमी आश्वयुक् कार्तिकेयेष्टो मार्गशीर्षो मृगोत्तमः पूषेश्वरः फाल्गुनात्मा वसन्तश्चैत्रको मधुः राज्यदोभिजितात्मेयस्तारेशस्तारकद्युतिः प्रतीतः प्रोर्जितः प्रीतः परमः परमोहितः परः पञ्चभूः पञ्च वायुपूज्य परिग्रह पुराणागमविद्योगी महिषो रासभूग्रजः ग्रहो मेषो मृषो मन्दो मन्मथो मिथुनाकृतिः कल्पभृत्कटको दीपो मर्कटः कर्कटो धृणिः कुक्कुटो वनजो हंसः परमहंसः शृगालकः सिंहासनाभूष्यो मद्गुरुमूषकवाहनः पुत्रदो नरकत्राता कन्याप्रीतः कुलोद्वः अतुल्यरूपो बलदस्तुल्यभृत्तुल्यसाक्षिकः अलिश्चापधरो धन्वी कच्छपो मकरो मणिः कुम्भभृत्कलशः कुब्जो मीनमांससुतर्पितः राशिताराग्रहमयस्तिथिरूपो जगद्विभुः प्रतापी प्रतिपत्प्रेयो द्वितीयो द्वैतनिश्चितः त्रिरूपश्च तृतीयाग्निस्त्रयीरूपस्त्रयीतनुः चतुर्थी वल्लभो देवो परागः पञ्चमीश्वरः षड्रसास्वादविज्ञानः षष्ठी षष्टिकवत्सलः सप्तार्णवगतिः सारः सप्तमीश्वररोहितः अष्टमी नन्दनोत्तंसो नवमी भक्तिभावितः दशदिक्पतिपूज्यश्च दशमी द्रुहिणोद्धृतः एकादशात्मगणयो द्वादशी युगचर्चितः त्रयोदशमणिस्तुत्यश्चतुर्दशस्वरप्रियः चतुर्दशेन्द्रसंस्तुत्यः पूर्णिमानन्दविग्रह दर्शो दर्शनश्च वानप्रस्थो महेश्वरः मौर्वी मधुरवाङ्मूल मूर्तिमान् मेघवाहनः महागजो जितक्रोधो जितशत्रुर्जयाश्रयः रौद्रो रुद्रप्रियो रुद्रो रुद्रपुत्रो घनाशनः भवप्रियो भवानीष्टो भारभृद्भूतभावनः गान्धर्वकुशलो कुण्ठो वैकुण्ठो विष्ठरस्रवाः वृत्रः विघ्नः सीरः समस्तदुःखतापः मञ्जुलो मार्जरो मत्तो दुर्गापुत्रो दुरालसः अनन्तचित्सुधाधूरो वीरो वीर्यैकसाधकः भास्वन्मुकुटमाणिक्यः कूजत्किङ्किणिजालकः शुण्डाधारी तुण्डचलः कुण्डलीमुण्डमालकः पद्माक्षः पद्महस्तश्च पद्मनाभसमर्चितः उद्धृताधारदन्ताढ्यो मालाभूषणभूषितः मारदो वारणो लोला श्रवणः शूर्पकर्णकः बृहदुल्लासनासाढ्यो व्याप्तत्रैलोक्यमण्डलः रत्नमण्डलमध्यस्थः कृशानुरूपशीलकः बृहत्कर्णाञ्चलोद्भूत वायुवीजितदिक्तटः बृहदास्य रवाक्रान्त भीतब्रह्माण्डभाण्डकः बृहत्पादसमाक्रान्त सप्तपातालदीपितः बृहद्दन्तकृताद्युग्र रणानन्दरसालसः बृहद्धस्तधृताशेष युधनिर्जितदानवः स्फुरत्सिन्दूरवदनः स्फुरत्तेजोऽग्निलोचनः उद्दीपितमणिः स्फूर्जन् नूपुरध्वनिनादितः चलत्तोयप्रवाहाढ्यो नदीजलकणाकरः भ्रमत्कुञ्जरसङ्घात वन्दिताङ्घ्रिसरोरुह ब्रह्माच्युतमहारुद्र पुरःसरसुरार्चितः अशेषशेषप्रभृति व्यालजालोपसेवितः गर्जत्पञ्चाननाराव व्याप्ताकाशधरातलः हा हा हू हू गतात्युग्र स्वरविभ्रान्तमानसः पञ्चाशद्वर्णबीजाख्य मन्त्रमन्त्रितविग्रह वेदान्तशास्त्रपीयूष धाराप्लावितभूतलः शङ्खध्वनिसमाक्रान्त
पातालादिनभस्तलः चिन्तामणिर्महामल्लो बल्लहस्तो बलिः कविः कृतत्रेतायुगोल्लास भासमान जगत्त्रयः द्वापरः परलोकैकः कर्मध्वान्त सुधाकरः सुधासिक्तवपुर्व्यासो ब्रह्माण्डादिकबाहुकः अकारादिक्षकारान्त वर्णपङ्क्तिसमुज्ज्वलः अकाराकार प्रोद्गीत ताननादनिनादितः इकार रेकार मत्राढ्य मालाभ्रमणलालसः उकारोकार प्रोद्गारी घोरनागोपवीतकः रिवर्णाङ्कितरिकारे पदमद्वय समुज्ज्वलः लृकारयुत लृकार शङ्खपूर्णदिगन्तरः एकारैककार गिरिजा स्तनपान विचक्षणः ओकारौकार विश्वादि कृतसृष्टिक्रमालसः अङ् अह वर्णावली व्याप्त पादादिशीर्षमण्डलः कर्णतालकृतात्युच्चैर् वायुवीजितनिर्झरः खगेशध्वजरत्नाङ्क किरीटारुणपादकः गर्विताशेषगन्धर्व गीततत्परश्रोत्रकः घनवाहनवागीश पुरःसरसुरार्चितः अंवर्णामृतधाराढ्य शोभमानैकदन्तकः चन्द्रकुङ्कुमजम्बाल लिप्तसिन्दूरविग्रह छत्रचामररत्नाढ्य भृगुटालङ्कृताननः जटाबद्धमहानर्घ मणिपङ्क्तिविराजितः झङ्कारी मधुपभ्रात गाननादविनादितः यौवर्णकृतसंहार दैत्याश्रिक्पर्णमुद्गरः ठकाराख्याफलास्वाद वेपिताशेषमूर्धजः ठकाराद्यढकाराङ्क ढकारानन्दतोषितः लवण्णामृतपीयूष धाराधारसुधाकरः ताम्रसिन्दूरपूजाढ्य ललाटफलकच्छविः थकारघनपङ्क्त्याति सन्तोषिताद्विजभ्रजः दयामृतहृदम्भोज धृतत्रैलोक्यमण्डलः धनदादिमहायक्ष संसेवितपदाम्बुजः नमिताशेषदेवौघ किरीटमणिरञ्जितः परवर्गापवर्गादि भोगच्छेदनदक्षकः फणिचक्रसमाक्रान्त गलमण्डलमण्डितः बद्धभ्रूयुगभीमोग्र सन्तर्जितसुरसुरः भवानी हृदयानन्द वर्धनैकनिशाकरः मदिराकलशस्फीत करालैककराम्बुजः यज्ञान्तराय सङ्घात सञ्जीकृतवरायुधः रत्नाकरसुताकान्ति क्रान्तिकीर्तिविवर्धनः लम्बोदरमहाभीमा वपुरदीप्तकृतासुरः वरुणादिदिगीशान स्वर्चितार्चनचर्चितः शङ्करैकप्रियप्रेम नयनान्दवर्धनः षोडशस्वरितालाप गीतगानविचक्षणः समस्तदुर्गतिसरिन् नाथोत्तारणकोड्डुपः हरादिब्रह्मवैकुण्ठ ब्रह्मगीतादिपाठकः क्षमापूरितहृत्पद्मा संरक्षितचराचरः ताराङ्कमन्त्रवर्णैका विग्रहोज्ज्वलविग्रह अकारादिक्षकारान्त विद्याभूषितविग्रह ॐ श्रीविनायको ॐ ह्रीं विघ्नाध्यक्षो गणाधिपः हेरम्बो मोदकाहारो वक्रतुण्डो विधिस्मृतः वेदान्तगीतो विद्यार्थी सिद्धमन्त्रः षडक्षरः गणेशो वरदो देवो द्वादशाक्षरमन्त्रितः सप्तकोटिमहामन्त्र मन्त्रिताशेषविग्रह गाङ्गेयो गणसेव्यश्च ॐ श्रीद्वैमातुरः शिवः ॐ ह्रीं श्रीं क्लीं ग्लौं गं देवो महागणपतिः प्रभुः इदं नाम सहस्रं तो महागणपतिः स्मृतं गुह्यं गोप्यतमं सिद्धं सर्वतन्त्रेषु गोपितं सर्वमन्त्रमयं दिव्यं सर्वविघ्नविनाशनं ग्रहतारामयं राशि वर्णपङ्क्तिसमन्वितं सर्वाविद्यामयं ब्रह्म साधनं साधकप्रियं
गणेशस्य च सर्वस्वं रहस्यं त्रिदिवौकसां यथेष्टफलदं लोके मनोरथप्रपूरणम् अष्टसिद्धिमयं श्रेष्ठं साधकानां जयप्रदं विनार्चनं विना होमं विना न्यासं विना जपम् अणिमाद्यष्टसिद्धीनां साधनं स्मृतिमात्रतः चतुर्थ्यामर्धरात्रे तु पठेन्मन्त्रे चतुष्पथे लिखेद्भोर्जे महादेवी पुण्यं नाम सहस्रकम् धारयेत्तं चतुर्दश्यां मध्याह्ने मूर्ध्नि वा भुजे योषिद्वामकरे चैव पुरुषो दक्षिणे भुजे स्तम्भयेदपि ब्रह्माणं मोहयेदपि शङ्करं वशयेदपि त्रैलोक्यं मारयेदखिलान् नृपोन् उच्चाटयेच्च गीर्वाणं शमयेच्च धनञ्जयं वन्ध्यापुत्रं लभेच्छीघ्रं निर्धनो धनमाप्नुयात् त्रिवारं यः पठेद्रात्रौ गणेशस्य पुरः शिवे नग्नः शक्तियुतो देवी भुक्त्वा भोगान्यथेप्सितान् प्रत्यक्षवरदं पश्येत् गणेशं साधकोत्तमः य इदं पठते नाम्नां सहस्रं भक्तिपूर्वकं तस्य वित्तादिविभवो दारायुः सम्पदः सदा रणे राजमये द्योते पठेन्नाम सहस्रकं सर्वत्र जयमाप्नोति गणेशस्य प्रसादतः इतीदं पुण्यसर्वस्वं मन्त्रनाम सहस्रकं महागणपतिः पुण्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामलतन्त्रे श्रीमदुच्छिष्टगणेशसहस्रनामस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गं गणपतये नमः।